व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीकेन शरणः अम्लानश्रीरमृतवृषदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। दिनद्वये तत्र पाठः नैव सञ्जातः। अद्य पुनः पाठः भवति। उरणरपरः इति सूत्रस्य व्याख्यानं प्रचलति साम्प्रतं। तत्र यः रपरः भवति सः पूर्वस्य अवयवः अन्त्यावयवः परस्य आद्यवयवः आहुसितभक्तः इति विचारः साम्प्रतं चलति तस्मिन् सूत्रे। तत्र अभक्तः इत्यस्य व्याख्यानं सञ्जातं। पूर्वस्य अन्त्यावयवः इत्यस्य व्याख्यानं सञ्जातं। तत्र यद् अन्त्यम् उदाहरणं वर्तते तत्र पूर्वस्य अन्त्यावयवस्य तद् वर्तते यक्स्वरश्च न सिद्ध्यति गीर्यते स्वयमेव पूर्यते स्वयमेव अचः कर्तृयकि इत्येव स्वरो न प्राप्नोति। एतस्मिन् सूत्रे अत्र विचारः जातः यत् अचः कर्तृयकि अत्र एवं विचारः वर्तते। यत् उपदेशे अजन्तानां कर्तृयकि परे आदिः उदात्तः लूयते केदारः स्वयमेव इति तत्र उदाहरणं दत्तम्। अत्र उपदेशे अजन्तः धातुः भवति लू इति, कर्तृयकि परे तस्य आदि अर्थात् लू घटकः उकारः तत्र उदात्तः भवति। अत्र पूर्वान् यदा परस्य आद्यवयवः क्रियते तर्हि अत्र किं भवति? कर्तृयकि परे आदि यः गी घटकः ईकारः तस्य उदात्तता स्यात्। किन्तु अत्र यदा पूर्वस्य अन्त्यावयवः स्वीक्रियते तर्हि यकारादि प्रत्याव्यवहित पूर्वत्व विशिष्टस्य गी इत्यस्य स्थितेरभावात् तत्र उदात्तता न स्यात्। अयं तत्र दोषः। भाष्यकारः समाधाति नैष दोषः, यतो हि अचः कर्तृ सूत्रे उपदेशे इति कथनं वर्तते। तो उपदेशे जन्तानां कर्तृयकि परे आदि उदात्तः भवति। तो उपदेशावस्थायां ग्री इति धातुः प्री इति धातुः अजन्तः वर्तते इति कृत्वा तत्र उदात्तता भवितुमर्हति। तत्र कश्चन दोषः नास्ति। एवं भूतं समाधानम् अत्र दत्तं वर्तते। परादि विषय अथवा पुनरस्तु परादिः इति विषये तत्र भाष्यकारः स्वकीयमतं स्थापयति। अर्थात् यदा अयं रपरः यः भवति रेफः सः
परस्य आद्यवयवः चेत् भवति तर्हि का हानिः इति प्रश्नः। एतस्मिन् विषये कात्यायनः सम्यक् प्रस्तौति। सः कथयति परादावकारलोपौत्व पुक् प्रतिषेधश्चङ्ग्युपधाह्रस्वत्वमिटो व्यवस्थाभ्यासलोपभ्यस्तादिस्वरो दीर्घत्वञ्च एवं भूतानि कार्याणि अत्र न भवितुमर्हन्ति। कथं न भवितुमर्हन्ति तत्र क्रमशः विचार्यते। यदि पराधिः अकारलोपः प्रतिषेध्यः कर्ता हर्ता अतो लोपः अर्धातुके इत्यकारलोपः प्राप्नोति। अत्र यदा पराद्यवयवः भवति रेफः तर्हि क्री धातुः त्रिच प्रत्यये गुणे च कृते सति रपरे च कृते कर्तृ हर्तृ इति भवति। अत्र अतो लोपः इति सूत्रार्धातुकोपदेशकाले यदकारान्तं तस्य लोपः स्यात् इति विषये अत्र अर्धातुके त्रिच परे अत्र क घटकस्य अकारस्य ह घटकस्य अकारस्य अतो लोपः इति सूत्रेण लोपः भविष्यति। तेन कर्ता हर्ता इति रूपयोः सिद्धिर्न स्यात्। एवं भूतानि अन्यानि उदाहरणान्यपि न सिद्धानि स्युः। अतः अत्र कारलोपस्य प्रतिषेधः कथनीयः। भाष्यकारः कथयति अत्र तु न कश्चन दोषः। कथं दोषः नास्ति? उपदेश इति वर्तते, अर्थात् उपदेशे यदकारान्तं तस्य अकारस्य लोपः स्यात्। तत्र विचार्यते यदि उपदेशः इति वर्तते धेनुतः कृणतः अत्र न प्राप्नोति। धेनुतः कृणतः इत्यत्र किं वर्तते? तत्र धिन्वी धातु वर्तते। धिवि धातुः अत्र यदा लट् लकारः द्विवचने तत्र प्रथमपुरुषे तस् प्रत्ययः धिवि तस् इति भवति। अत्र धिन्वे कृणव्यो रच इति सूत्रेण अत्र अत्वं भवति। तदनन्तरम् अत्वे सति अत्र यदा श्नु प्रत्ययः जायते तदा किं भवति? अत्र तत्र अतो लोपः सूत्रेण अकारस्य लोपे धीनु तस् इति भवति। तस् इत्यस्य यतोहि सार्वधातुकेन गिन्दद्भावः अतएव तन्नु घटकस्य उकारस्य गुणस्य अभावात् धेनुतः इति रूपं सिद्ध्यति इति प्रक्रियायाः स्वरूपं वर्तते। अत्र यद् अत्वं भवति तदत्वं तत्र उपदेशावस्थायाः नास्ति। अतः उपदेशावस्थायाः तस्य अकारस्य अभावात्, यतोहि अत्र तु अकारः विधीयते धिन्वी कृणव्यो रचः इति सूत्रेण। अत्र अकारान्तादेशः भवति, उप्रत्ययश्च भवति शब्द विषये। तर्हि कथम् अत्र स्यात्? अत्र उच्यते अतएव अत्र उपदेशग्रहणं क्रियते चेत् धेनुतः कृणुतः इति रूपं न स्यात्। यतोहि अत्र धिन्वी कृणवी यः धातु भवति तत्र यदा अनेन सूत्रेण धिन्वी कृणवृचि इति सूत्रेण अकारान्तादेशः क्रियते उप्रत्ययश्च क्रियते तदा धीन आ उ तस् इति भवति। अकारस्य लोपे धीन उ तस् इति भवति। अनन्तरं सकारस्य ऋतुविसर्गे धीनुतः इति रूपं सिद्ध्यति। तत्र कारस्य लोपः एव न स्यात्। कथम् एतस्य सिद्धिः भवेत् इति कृत्वा अत्र भाष्यकारः कथयति यत्र उपदेशग्रहणं न करणीयम्। यदा उपदेशग्रहणं न क्रियते तर्हि कर्ता हर्ता इत्यत्र दोषः प्राप्नोति। तदर्थं तस्य प्रतिषेधः करणीयः
किमपि नूतन वाक्यमेव आचरणीयं येन तत्र अकारस्य लोपः न भवेत्। भाष्यकारः पुनः अपि कथयति तथापि न दोषः। कथं? नोपदेशग्रहणेन प्रकृतिः अभिसंबध्यते, किं तर्हि आर्धातुकम् अभिसंबध्यते, आर्धातुकोपदेशे यदकारान्तम् इति तत्र सूत्रस्य अर्थः भवति। अतुलोपायि सूत्रस्य अर्थविधाने तत्र उपदेशग्रहण अर्थात आर्धातुकोपदेशकाले यदकारान्तं तस्य कारारूपस्य। तो आर्धातुकोपदेशकाले यदकारान्तं, तो आर्धातुकोपदेशकाले यदकारान्तम् इत्यवस्थायाम् अत्र कर्ता इत्यत्र नास्ति। उपदेशावस्था आर्धातुकोपदेशकाले तत्र क्रि इति रूपं वर्तते, किन्तु अत्र धिन्वा कृण्व इत्यत्र धिन्वी कृण्वी इत्यत्र किमस्ति? आर्धातुकोपदेशकाले अकारान्तता भवति। यतोहि तस्मिन् समये धिन्वी कृण्वति सूत्रेण अत्वे सति तर्हि आर्धातुकोपदेशकाले तत्र अकारान्तत्वं सिद्ध्यति। समाधे तत्र अकारस्य लोपः भवति, तत्र न भवति। फलतः तत्र नूतनस्य वाक्यविधानस्य आवश्यकता एव नास्ति इति वक्तुं शक्यते। औत्त्वम् औत्त्वं च प्रतिषेध्यम् चकार जहार आत् औलडः इति औत्त्वं प्राप्नोति। अत्र का प्रक्रिया वर्तते? क्री धातुः री धातुः, अत्रापि लिट् लकारः प्रथमपुरुषे एकवचने, क्री आ ल्री क्री ल ह्री ला इति भवति, तस्य स्थाने तिवादेशः, तत्स्थाने डल आदेशः, क्रिया ज्रीहा द्वित्वाभ्यासादिकार्ये कृते सति चकार जहार इति रूपं भवति। अत्र यदा रेफः परस्य आद्यवयवः भवति तर्हि अत्र आत औडलः इति सूत्रेण, यतोहि अत्र चकार इति घटकः, का घटकः आकारः दीर्घः, जहार इत्यत्रापि हा घटकः आकारः दीर्घः, तस्मात् परः यः ळल् वर्तते अ इति तस्यैव अव्ययः रेफोऽपि भवति। तेन अत्र ळलः स्थाने औ इति आदेशे सति चकौ जहौ इति रूपं स्यात्। यतो रेफ विशिष्टस्य अकारस्य स्थाने अत्र औ भवेत्, तेन चकौ जहौ इति रूपं स्यात्, चकार जहार इति रूपं न स्यात्। अतः अत्र एतस्य पूर्वस्य आद्यवयवः न स्वीकरणीयः। अत्रापि उच्यते नैष दोषः निर्दिश्यमानस्य आदेशः भवन्ति इत्येव न भविष्यति। यतोहि अत्र निर्दिश्यमानस्य आदेशः भवति। तो आतौ लडः इत्यस्य निर्देशः कः? अत्र आकाराव्यवहित परत्व विशिष्टः यः ळल् तस्यैव स्थाने तत्र औ इति भवति। अत्र अकाराव्यवहित परत्व विशिष्टः ळल् नास्ति, मध्ये रेफस्य व्यवधानात्, अतः अत्र न भविष्यति। अत्रापि दोषः नास्ति। तत्र पुनः भवति यस्तर्हि निर्दिश्येत् तस्य कस्मान्न भवति। अर्थात यः निर्दिष्टः वर्तते आकारः तस्य कथं भवति? रेफस्य स्थाने मा भवतु, ळल् घटकस्य ळलः यः अकारः तस्य स्थाने तु भवितुमर्हति, न कश्चन दोषः। तत्रोचे तत्रापि न भवितुमर्हति। यतोहि सूत्रार्थः कः वर्तते? सूत्रार्थः वर्तते अकारान्ताव्यवहित परत्व विशिष्टस्य ळलः औ इति भवति। अत्र तादृशी स्थितिर्नास्ति, रेफस्य मध्ये व्यवधानात्, अतः अत्र न भवितुमर्हति। एवम् अत्र दोषः दत्तः। तस्य अनन्तरं दोषः वर्तते पुक् प्रतिषेधः। पुक्ष प्रतिषेध्यः कारयति हारयति। अत्र किं वर्तते? क्री धातुः ह्री धातुः, तस्मात् तत्र णिच् प्रत्ययः अचोणिति वृद्धिः कारि हारि इति रूपं भवति। अत्र किं स्यात्? अत्र सूत्रस्य प्रवृत्तिर्भवति अर्ति ह्री ब्लीरि क्नुयि क्ष्मायातां पुङ्णप्। इस सूत्र से अत्र णी परे वर्तते, यतोहि अत्र रेफः परस्य आद्यवयवः भवति इति कृत्वा
णेरवयवत्वं तत्र सिद्ध्यति। तेन णी परे अत्र आकारान्तः भवति का इति हो इति तत्र पुगागमः स्यात्। तेन कार्पि हार्पि इति स्वरूपस्य कार्पयति हार्पयति इति रूपसिद्धिः स्यात्। तदर्थम् अत्र पुकः प्रतिषेधः कथनीयः इति दोषः अत्र वर्तते। एतस्य दोषस्य विषये किमपि न कथितं वर्तते, अतः अयं दोषः भवत्येव इति जानीमः। चङ्ग्युपधाह्रस्वत्वं च अत्र चङ्ग्युपधाह्रस्वत्वं न सिद्ध्यति। यथा तत्र प्रयोगः वर्तते अचीकरत् अजीहरत्। अत्र कारयति हारयति स एव धातुः अत्र वर्तते ण्यन्तः। तो णौ परे अत्र चङ्ग्युपधायाः चङ्गि परे णौ अत्र ह्रस्वः भवति। यदा परादित्वम् अत्र स्वीक्रियते तर्हि ह्रस्वः एव न स्यात्। कथं ह्रस्वः न स्यात्? यदि उपधायाः ह्रस्वः भवति अत्र उपधात्वम् एव न सिद्ध्यति। यतो अलन्त्यात् पूर्व उपधा अन्त्यात् अलः पूर्ववर्ण उपधा संज्ञा स्यात् इति तत्र सूत्रार्थः। यदा तत्र रेफः पूर्वस्य अन्त्यावयवः भवति स्म तदा रेफः पर भवति अन्त्यः वर्णः, तस्मात् पूर्वः भवति अकारः आकारः। तस्य उपधायां सत्त्वा तत्र ह्रस्वः भवति, किन्तु अत्र रेफः परस्य अवयवः भवति, आद्यवयवः, पूर्वस्य अन्त्यावयवः नास्ति। अतः अत्र णी परे का घटकः यः आकारः हा घटकः यः आकारः स उपधायां नास्ति, अतः तत्र ह्रस्वः एव न स्यात् इति अयं दोषः। एवमेव इटो व्यवस्था इटश्च व्यवस्था न कल्पते। आस्तरिता निपरिता अत्र कथं न भवति? इडागमः कथं न स्यात्? इडागम व्यवस्था न स्यात्। इडागमः तु भवितुमर्हति, किन्तु तत्र व्यवस्था न भवितुमर्हति। कथं न भवितुमर्हति? यतो हि आर्धात्कस्य इड् बलादेः इत्र बलादेरार्धात्कस्य इडागमः भवति। यदा रेफः परादिः स्यात् तर्हि आस्तारिता इत्यत्र निपरिता इत्यत्र रेफात् पूर्वम् इडागमः स्यात्, रेफात् पश्चात् तत्र इडागमः न स्यात्। यतो हि रेफम् आदायामपि बलादित्वं भवति, त्रि इत्यस्य बलादित्वं भवति। तो यत्र त्रिच् प्रत्ययः जायते आङ्पूर्वक स्त्री धातोः आङ्पूर्वक प्री धातुः त्रिच् प्रत्यय कृते सति निपूर्वक त्रिच् धातु प्री धातुः त्रिच् प्रत्यय कृते सति आस्तरिता निपरिता इति रूपं जायते। तो अत्र इडागमः रेफात् पूर्वं स्यात्। रेफात् परः अर्थात् त्रिचः यद्यपि भवति, किन्तु त्रिचः एव अवयवः भवति रेफोऽपि इति कृत्वा रेफात् पूर्वम् इडागमः स्यात्। अतः इड् व्यवस्था अत्र न सिद्ध्येत। एवं अभ्यासलोपश्च वक्तव्यः ववृते ववृधे। अत्र अभ्यासस्य इति हलादिशेषः न प्राप्नोति। कथं न भवति? यतो हि यथा तत्र यदा अत्र व्री इति धातुः वर्तते, अत्र वृत् वर्तने इति धातुः वर्तते। अत्र लिट् लकारः तप्रत्यालिट् तजयोरे सिरेच् इति सूत्रेण अत्र तकारस्थाने एष आदेशे सति व्रीते इति भवति, वृत ए इति भवति। अत्र द्वित्वाभ्यासाधिकारे सति यदा अत्र उरश्च इत्यनेन अत्र अत्वं भवति, रेफः भवति, तो वर वृत ए इत्यवस्थायां यः रेफः सः वृतः अवयवः भवति, न तु अभ्यासस्य अवयवः। तेन अभ्यासस्य अवयवत्वाभावात् रेफस्य लोपः एव न स्यात्। तेन किं भवेत्? तत्र वर वृते इति रूपं स्यात्, ववृते इति रूपं न भवितुमर्हति। अतः अत्र हलादिशेष
सा व्यवस्था अपि न भवति, अयं दोषः आपतति तत्र। एवमेव अभ्यस्तस्वर विषयेपि चर्चा वर्तते। अभ्यस्तस्वरश्च न सिद्ध्यति। तत्र पिपरुः, तत्र प्रयोगः अत्र दत्तः वर्तते भाष्ये, मा स्म हि ते पिपरुः मा हि स्म ते बिभरुः। सूत्रं वर्तते अभ्यस्तानाम् आदिः इति सूत्रं वर्तते। यत् सूत्रम् अत्र कार्यं करोति, अत्र अभ्यस्तानाम् आदिः सूत्रस्य किं तात्पर्यं वर्तते? एतस्य अर्थः वर्तते अनिट्यजादौ लसार्धातुके परे अभ्यस्तानाम् आदिः उदात्तः। तो अनिडादौ आर्धधातुके परे, तो अत्र अजादौ अनिट्यजादौ लसार्धातुके परे, तो अत्र पिपरुः बिभरुः इत्यत्र तो अनिट्यजादि लसार्धातुकं भवति उ इति। अत्र यतोहि अत्र झे स्थाने अत्र उस् आदेशः भवति। तो तस्मिन् परे अत्र लसार्धातुके परे आदिः कः भवति? तो आदिः यत्र पिपर उ इत्यवस्थायां बिभर उ इत्यवस्थायां पिपर इत्यस्य बिभर इत्यस्य उभे अभ्यस्तम इति सूत्रेण अभ्यस्त संज्ञा वर्तते। प्री इत्यवस्थायाम् एव जाति यदा द्वित्वं भवति। किन्तु अत्र किमस्ति, यदा परादिः स्वीक्रियते तर्हि रेफः अत्र किं स्यात्? अत्र व्यवधान रूपेण भवेत्। तत्र यतोहि अत्र अजाद लसार धातुके धातुका व्यवहित पूर्वत्व विशिष्टः अभ्यस्तः नास्ति मध्ये रेफस्य व्यवधानात्। अतः अत्रापि अनेन सूत्रेण अभ्यस्तानामादि इति सूत्रेण अत्र उदात्तता न भवेत्। अतः एष तस्य दोषस्य तत्र निवारणाय अत्र रेफः परादित्वरूपेण न स्वीकरणीयः। अपरः दोषः वर्तते तादिस्वरः। तादिस्वरश्च न सिद्ध्यति। प्रकर्ता प्रकर्तुम्, प्रकर्ता अत्र त्रिच् प्रत्ययः, प्रकर्तुम् अत्र तुमुन् प्रत्ययः। अत्र किं भवति? अत्र सूत्रं वर्तते तादौ च नीति कृत्यतौ। एतत्सूत्रस्य अर्थः वर्तते तकारादौ नीति तु शब्द वर्जिते कृति परः अनन्तरः गति प्रकृत्या। अत्र पश्यन्तु तावत् तकारादौ नीति तु वर्जिते कृति परे। अत्र तकारादि प्रत्ययः वर्तते प्रकर्ता च त्रिच् प्रत्ययः, प्रकर्तुम् अत्र तुमुन् प्रत्ययः। अनयोः कृत प्रत्ययोः परयोः अत्र अनन्तरः गतिः प्रकृत्या। तो अनन्तरः गतिः प्रकृत्या भवति, अर्थात् पूर्व प्रकृति स्वरः अत्र विधीयते। तो अत्र तत्र गतिसंज्ञकः प्र इति वर्तते। क्रि धातुः पूर्वः यदा भवति तदैव स्यात्। अत्र तादि प्रत्ययाव्यवहित पूर्वत्व विशिष्टः अनन्तरः गतिर्नास्ति मध्ये रेफस्य व्यवधानात्। अतः अत्रापि पूर्व प्रकृति स्वरस्य स्थितिर्न भवितुमर्हति इति कृत्वा अयमपि दोषः जायते। अत्र भाष्यकारः कथयति अत्र दोषः तथा तु न भवति, नैष दोषः उक्तमेतत् कृदुपदेशे वा कृतुपदेशे वा ताद्यर्थम इडर्थम। अत्र कहते उपदेशावस्थायां, तो उपदेशावस्थायां तो क्री इति रूपं भवति, तो तर्हि तत्र व्यवधानं नास्ति कस्यचित्। अतः तत्र तादौ च निति कृत्यतौ इति सूत्रेण स्वर विधानम् अर्थात् पूर्व प्रकृति स्वर विधानम् अत्र भवितुमर्हति गतिसंज्ञकस्य। फलतः अयं दोषः नास्ति। अनन्तरं दोषः तत्र दीयते दीर्घत्वं च न सिद्ध्यति। गीः पूः
रेफ वकारान्तस्य धातुः इति दीर्घत्वं न स्यात्। अत्र ग्री धातुः प्री धातुः वर्तते। अत्र क्विप् प्रत्ययः भवति। क्विप् प्रत्यये सति अत्र ईत्वे सति अत्र रपरः भवति। गिरपुर इति जायते। स्वादिकार्ये कृते सति अत्र भ्रोरुब्धायाः दीर्घ इति सूत्रेण उबधाभूतस्य इकारस्य उकारस्य दीर्घ भवति। किन्तु अत्र दीर्घः न स्यात्। कथं दीर्घः न स्यात्? यतो उपधाभूतस्य रेफवान्त धातु उपधाभूतस्य अचः दीर्घः भवति। अत्र उपधाभूतः तत्र ईकारः नास्ति। यतोहि यः रेफः वर्तते स तु परस्य आद्यवयवः वर्तते। अतः गिर इति समुदायस्य अवयवः रेफः नास्ति। तदा उपधाभूतस्य इकारस्य उकारस्य अभावात् अत्र दीर्घः न स्यात् इति एवं भूतः एते दोषाः अत्र दत्ताः सन्ति। अत्र ये च दोषाः दत्ताः सन्ति तेषु तत्र प्रथमः दोषः वर्तते एव, द्वितीयः अत्रापि तत्र वर्तते, तृतीयौपि वर्तते, चतुर्थः अपि वर्तते एव। अत्र तादिस्वरः इति विषयकः यः दोषः अत्र दत्तः सः बारितः। तो एवं रूपेण एवं भूताः दोषाः सन्ति। अत्र किं करणीयं? यतोहि अभक्त विषयेपि दोषाः दत्ताः सन्ति, पूर्वान्त विषयेपि दोषाः दत्ताः सन्ति, परादि विषयेपि दोषाः दत्ताः सन्ति। तर्हि किं करणीयम्? अर्थात् यः रेफः वर्तते रपरः इति सूत्रेण विहितः तस्य कियत् रूपं स्वीकरणीयं? परादित्वं, पूर्वान्तत्वम्, अभक्तत्वं वा इति चिन्ता जायते। एतस्मिन् विषये भाष्यकारः अत्र यत् प्रतिपादितवान् तस्मिन् विषये ध्यानं देयम्। यतोहि पूर्वान्तः करिष्यते इति विषये ये च दोषाः दत्ताः तेषां समेषां शमनं विधाय पूर्वान्तत्वमेव साधितवान् भाष्यकारः रपर विषये अस्माद्धेतोः पूर्वान्तपक्षः सिद्धान्तपक्षः वर्तते इति स्वीक्रियते। अधुना सूत्रं वर्तते अलोन्त्यस्य। एतस्य विचारः अपि भवति। अत्र षष्ठी निर्दिष्टोऽन्तस्याल आदेशः स्यात् इति तत्र वृत्तिः वर्तते। अर्थात् षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः भवति इति सामान्येन तस्य अर्थः वयं कर्तुं शक्नुमः। अलोन्त्यस्य इति सूत्रविषयेपि विचारः भवति। अत्र भूयान् विचारः वर्तते। अत्रापि तत्र पूर्वं विचारः वर्तते अलोन्त्यस्य इति सूत्रे यत् अल् इति वर्तते इति कस्य विशेषणं वर्तते? अन्त्यस्य विशेषणं वर्तते अथवा आदेशस्य विशेषणं वर्तते इति प्रश्नः। किमिदम् अलग्रहणम् अन्त्यविशेषणम् आहुष्यित आदेशविशेषणम्। तत्र पूर्वं प्रथमदृष्ट्या यः सूत्रम् अस्माभिः अवलोक्यते अलोन्त्यस्य, अलः इत्यपि षष्ठ्यन्तं पदम्, अन्त्यस्य इत्यपि षष्ठ्यन्तं पदम्। तेन इत्थमेव प्रतीयते यत् अलः इति अन्त्यस्य इत्यस्य विशेषणं वर्तते, आदेशस्य विशेषणं तु न भवितुमर्हति। यद्यपि आदेशपदम् अत्र नास्ति चेत् तस्य आक्षेपः क्रियते, तदा तथा भवितुं कर्तुं शक्यते। किन्तु तदा अलः इति षष्ठ्यन्तपदस्य तत्र समन्वयः न भवितुमर्हति। तर्हि कथम् भूतः प्रश्नः उत्थापितः वर्तते भगवता भाष्यकारेण इति प्रश्नः कश्चन भवति, यस्य प्रश्नस्य उल्लेखः नास्ति। किन्तु तत्र एवं विचारणीयं,
यत विभक्ति विपरिणामः क्रियते एवं भूतायाम अवस्थायां यदा विचारः भवति कुत्रापि विशेषण विशेष्य संबंध निर्धारणे तदा तत्र विभक्ति विपरिणामः क्रियते। तो अत्र विभक्ति विपरिणामः भवितुमर्हति। तेन किं स्वरूपं स्यात्? तर्हि अन्त्यस्य अलन्त्यस्य इति रूपं स्यात् तस्य। तो एवं सूत्रस्य रूपद्वयं भविष्यति। अलोन्त्यस्य इति एकं रूपम्, अलन्त्यस्य इति द्वितीयं रूपम्। तर्हि अर्थः कः स्यात्? तत्र प्रथमः अर्थः भवति, अर्थात् यदा अलः इति पदम् अन्त्यस्य विशेषणं भवति तदा अन्त्यस्य अलः आदेशः स्यात् इति रूपं भवति। यदा आदेशस्य विशेषणम् अल इति भवति तदा अन्त्यस्य आदेशः अल स्यात्। अन्त्यस्य आदेशः अल स्यात् इति स्वरूपं स्यात् अर्थस्य। तर्हि किं करणीयम् अत्र? कीदृशं स्वरूपम् एतस्य सूत्रस्य स्वीकरणीयम्, अथवा अल इति यत् पदं वर्तते तत् कस्य विशेषणं स्यात्? अन्त्यस्य वा विशेषणं स्यात्? आहोस्वित् आदेशस्य विशेषणं स्यात् इति विषये प्रश्नः भवति। किं चातः? अथवा एवं भूतेन विधानेन किं सिद्ध्यति? तत्र भाष्यकारः एकं विकल्पं पूर्वं प्रस्तौति। यदि अन्त्य विशेषणम् आदेशः अविशेषितः भवति, यदा अन्त्यस्य विशेषणम् अलः इति भवति तर्हि आदेशः अविशेषितः अर्थात् सामान्यः भवति, निर्विशेषः भवति इत्यर्थः। बहुधना निर्विशेषः का हानिः? अत्र उच्यते तत्र दोषः। तत्र को दोषः? अनेकालप्यादेशो अन्त्यस्य प्रसज्येत। यतो हि यदा अल आदेशस्य विशेषणं भवति तर्हि अल रूपः एव आदेशः भवति, किन्तु यदा अन्त्यस्य विशेषणं भवति तदा अनेकालप्य आदेशः अन्तस्य प्रसज्येत, अन्तस्य प्राप्नुयात्। तदर्थम् अयं विचारः करणीयः। तदा उच्यते यदि पुनः अलन्त्यस्य इत्युच्येत तत्र अयमप्यर्थः तत्र अयमप्यर्थः अनेकांशि सर्वस्य इत्येतन्न वक्तव्यं भवति। इदं नियमार्थं भविष्यति, अलेव अन्त्यस्य भवति नान्य इति। अत्र उच्यते अत्र लाभद्वयम्। किञ्च तल्लाभद्वयं वर्तते। प्रथमः लाभः भवति यत् आदेशः विशेषितः भवति, तेन अलरूपः एव आदेशः भवति, अनेकाल आदेशः अन्त्यस्य न भवति। एकः लाभः। अपरा लाभः वर्तते अनेकाल्शि सर्वस्य इति सूत्रस्य आवश्यकता न भवति। तदा तत्र इति अपरः लाभः स्यात् लाघवत्वात्। कथं तत्र एतत् सूत्रस्य आवश्यकता न भविष्यति? तत्र उच्यते इदं नियमार्थं भविष्यति, अल एव अन्त्यस्य भवति न अन्यः। यह अलरूपः आदेशः स एव अन्त्यस्य स्थाने स्यात्, यह अनेकालरूपः आदेशः स अन्त्यस्य स्थाने न भवति। तेन उपस्थितः सर्वस्य स्थाने स्वतः एव भविष्यति। तर्हि अनेकाल्शि सर्वस्य सूत्रस्य का आवश्यकता स्यात् इति एतत् सूत्रं व्यर्थं स्यात्। अत्र भाष्यकारः समादधाति एवमपि अन्त्यः अविशेषितः भवति। अर्थात् यदा अल इति पदम् आदेशस्य विशेषणं स्यात् तर्हि आदेशस्तु विशेषितः स्यात्, किन्तु अन्त्यः अविशेषितः स्यात्। तत्र इत्थं वक्तुं शक्यते भवतु नाम अविशेषितः। का हानिः? अत्र उच्यते अत्र दोषः वर्तते। कश्च दोषः?
वाक्यस्यापि पदस्यापि अन्तस्य प्रसज्येत। वाक्यस्य यः अन्त्यः वर्तते तो वाक्यस्य अन्त्यः कः भवति? तस्य अवयवः भवेत्। कस्य अवयवः स्यात्? तत्र पदरूपः अवयवः स्यात्। तो वाक्यस्य यः अन्त्यावयवः पदं वर्तते तस्य स्थाने आदेशः प्रसज्येत्। पदस्य तत्र यः वर्णः वर्तते तस्य वर्णस्य स्थाने स्यात्। अत्र अयं दोषः भवेत्। अतः एवं न करणीयम्। तदा भाष्यकारः पुनः अपि विचारयति, यदि खल्वपि एषः अभिप्रायः तत्र तन्न क्रियेत इति अन्त्यविशेषणेऽपि सति तन्न करिष्यते। अर्थात एवं उच्यते अत्र यत् एतत् सूत्रं यद् वर्तते तत् अल् इति अन्तस्यैव विशेषणं न तु आदेशस्य विशेषणम् इत्येव स्वीक्रियते। अर्थात अयं यदि खल्वप्येषो अभिप्रायः तन्न क्रियेत इति अन्त्यविशेषण तेऽपि सति तन्न करिष्यते। अर्थात अन्त्यविशेषण स्वीकारेऽपि यः लाभः तत्र दत्तः वर्तते स लाभः अत्रापि प्राप्तुम् अर्हति। कथं? ङिच्च अलोन्त्यस्य इत्येतत् नियमार्थं भविष्यति। अर्थात अत्र ङिच्च अलोन्त्यस्य इति नियमार्थं भविष्यति। ङिच्च इति तु हि ङिदनकालोप्यन्तस्यैव स्यात् इति सूत्रार्थः वर्तते तत्र। तु ङिदेव अनेकाल अन्त्यस्य भवति नान्यः। एवं रूपेण तत्र स्वत एव तत्र अनेकाल आदेशः यः वर्तते स अन्त्यस्य स्वयमेव न स्यात्। तदर्थं तत्र अनेकाल सर्वस्य सूत्रस्य तत्र आवश्यकता स्यादेव। तत्र ङिच् इति सूत्रस्य तत्र नियमार्थतापि स्यात्। इत्थं तत्र अयमपि लाभः अतिरिक्तः भवति एतस्मिन् पक्षे। फलतः अत्र अन्त्यस्य इत्यस्य विशेषणम् अलः भवति न तु आदेशस्य इति निश्चीयते। अग्रे पुनः एतस्य प्रयोजन विषये जिज्ञासा वर्तते। किमर्थं पुनरिदमुच्यते? एतत् सूत्रं यदुच्यते किमर्थमस्ति? तदा उच्यते अलोन्त्यस्य इति स्थाने विज्ञातस्य अनुसंहारः। अर्थात अलोन्त्यस्य इत्युच्यते स्थाने विज्ञातस्य अनुसंहारः क्रियते स्थाने प्रसक्तस्य। तात्पर्यं किं वर्तते तस्य? अत्रापि षष्ठी स्थाने योगा इति सूत्रेण षष्ठी अनुवर्तते। स्थानेपि अनुवर्तते। षष्ठी स्थाने योगा इत्यत्र षष्ठी इति स्थाने इति अनुवर्तते। अत्र एवं वक्तुं शक्यते किम अलोन्त्यस्य इति सूत्रे षष्ठी स्थाने योगा इति परिभाषा सूत्रस्य अत्र संबंधः भवितुमर्हति न वा? पूर्वमित्थं विचार्यते। यद्यपि अयं विचारः कुत्रापि न समागतः, किन्तु मम बुद्धौ अयं तत्र विचारः आगतः इति तत्र भवतां सर्वेषां समक्षं प्रस्तौमि। अत्र अनुवर्तनं कथं क्रियते? एतत् सूत्रस्य अत्र यथा विधिसूत्रेषु तत्र एताः परिभाषासूत्राणि तथा यत्र तत्र तस्य संस्कारं कुर्वन्ति, तो एतस्य अलोन्त्यस्य इति परिभाषासूत्रस्य षष्ठी स्थाने इति परिभाषासूत्रं तत्र तस्य संस्कारं कथं कर्तुम् अर्हेत्? तत्र अग्रे तस्य विचारः वर्तते यत् उभेपि सूत्रे परिभाषासूत्रे स्तः तो गुणानां च परार्थत्वात् असंबन्धः समत्वात्। अत्र ये गुणाः भवन्ति ते परार्थाः भवन्ति, तेषां परस्पर संबन्धः न भवितुमर्हति। न हि भिक्षुकः भिक्षुकान्तरं याचितुमर्हति सत्यन्यस्मिन् भिक्षुके इति भाष्यकारः तत्र उक्तवान्। अतएव अत्र यानि अत्र
एतानि परिभाषासूत्राणि सन्ति तानि परस्परम् अन्यस्य परिभाषासूत्रस्य संज्ञासूत्रस्य वा संस्काराय न प्रवर्तन्ते। अतएव अत्र असंबंधः वर्तते, किन्तु अर्थनिर्धारणाय अनुवृत्तिः कर्तुं शक्यते। अतः षष्ठी स्थाने योगा इति सूत्रात् षष्ठी इति स्थाने इति पदद्वयम् अत्र अनुवर्तते। तेन अत्र अतएव सूत्रेऽपि षष्ठी निर्दिष्टः अन्त्यस्य अलादेशः स्यात्। तो अत्र षष्ठी स्थाने यः आदेशः प्राप्नोति सः अन्त्यस्य अलः भवति एवं रूपेण अत्र सूत्रस्य अर्थः निष्पद्यते। एतदेव अत्र सूचयति अलः अन्त्यसित्युच्यते स्थाने विज्ञातस्य अनुसंहारः क्रियते। स्थाने विज्ञातस्य तत्र यस्मिन् स्थाने तत्र प्रसक्तः वर्तते आदेशः सः अन्त्यस्य अलः स्यात् एवं रूपेण अनुसंहारः क्रियते। तस्य तादृश स्वरूपस्य निर्धारणं क्रियते। अनुसंहारः नाम उपसंहारः, तत् स्थानिकत्वमात्रं क्रियते इत्यर्थतात्पर्यं भवति तस्य। अत्र इतरथा ह्यनिष्ट प्रसंगः अर्थात एवं न स्वीक्रियते तदा अनिष्ट प्रसंगः स्यात्। कुत्र अनिष्ट प्रसंगः स्यात्? टित् किन् मितोऽपि अन्त्यस्य स्युः। यतोहि एतेपि तत्र विधेयरूपाः। तत् किं स्यात्? ये विधेयाः सन्ति सर्वे विधेयाः अन्त्यस्य यत्र षष्ठी निर्देशः वर्तते, यत्र षष्ठी तत्र यत्र तत्र विधेयत्वं वर्तते, तस्य सर्वेषां विधेयानां तत्र अन्त्यस्यैव स्थाने स्वरूपत्वं स्यात्। तो अत्र वक्तुं शक्यते टिन्किन् मितः एते तत्र अन्त्यस्य कथं स्युः। तत्र तु निर्देशः वर्तते। मृचोन्त्यात्पर इति सूत्रं वर्तते, आद्यन्तो टकितो इति वर्तते। तत्र एवमस्ति यत् अत्र तत्र एवं स्यात्, अत्र यः टित् वर्तते, यः कित् वर्तते, यः मित् वर्तते, सः कुत्र भवेत्? तर्हि अन्त्यस्य यः आदिः तत्र स्यात्। यथा अत्र त्रिच वर्तते, तस्य इडागमः भवति अर्धात्मकस्य एड्बलादेः, यथा लविता इति वर्तते। तो अत्र इडागमः कुत्र भवेत्? अन्त्यात् यत् पूर्वं वर्तते तस्य आदौ स्यात्। तर्हि एवं भूतः अर्थः कथं भवितुमर्हेत्? यतोहि अत्र अलोन्त्यस्य इति सूत्रस्यपि प्राप्तिर्भवति, आद्यन्तो टकितो इति सूत्रस्यापि भवति टित् विषये, मिद् विषये मिद्योन्त्यात्पर इति सूत्रस्य प्राप्तिर्भवति। तो अत्र अन्त्यस्य इत्यपि सम्बन्धः स्यात्। तर्हि अत्र आद्यन्तो टित् कितौ यस्य उक्तौ तस्य आद्यन्तावस्थः, तेन अत्र अन्त्यः भवति त्रिच घटकः चकारः, तस्य आदिर्भवति ऋकारः। तस्मात् पूर्वं स्यात् इडागमः। एवमेव यत्र कित् भवति सः त्रिच चकारानन्तरं स्यात् यत् कित्र, एवं रूपेण यत् कुत्रापि स्यात् तस्य अन्त्यः स्यात्। मित् अपि तत्रैव तथैव स्यात्। एवं एतेषाम् अव्यवस्था भवेत्। एतेपि अन्त्यस्य अन्त्यम् आदायैव तेषां निर्धारणं स्यात् इति अनिष्टस्य प्रसंगः। अस्माद् हेतोः यदा षष्ठी निर्देशः एवं रूपेण क्रियते तो षष्ठी स्थाने प्रसक्तता एते दोषाः न भवन्ति। यदि पुनरयं योगः अत्रापि तत्र विचारः भूयान् विचारः आगच्छति। यदि पुनरयं योगशेषः विज्ञायेत, अर्थात् तत्र षष्ठी स्थाने योग इत्यनेन एकवाक्यता करणीया स्यात्। तर्हि किं स्यात्? तत्र उच्यते अत्र
एवं स्यात् शास्त्रे या षष्ठी सा अन्त्ये अलि सा च स्थाने योगैव एवं रूपेण नियमः स्यात्। अत्र यदा षष्ठ्याः स्थाने योग इत्यनेन सम्बन्धः एवं रूपः सम्बन्धः स्यात् तत्र न तु स्थाने विज्ञातस्य पश्चात् अनुसंहारः। एवं अत्र दोषः दत्तः। भाष्यकारः पुनः समाधादाति योगशेषे च किम् अनिष्टं प्रसज्येत टिन्किद मितोपि अन्त्यस्य स्युः तस्मात् सुष्ठु उच्यते अलोन्त्यस्य इति स्थाने विज्ञातस्य अनुसंहारः इत्यर्थः अनिष्ट प्रसंगः। अर्थात अत्र षष्ठीय स्थाने योग इति संपूर्ण सूत्रस्य अत्र योगशेषः न स्वीक्रियते। अर्थात तत्र एक वाक्यता न क्रियते संपूर्ण सूत्रेण, अपितु अत्र स्थाने इति तत्र अनुवर्तते। तेन अत्र तत्र षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। एवं रूपेणैव एतस्य सूत्रस्य अर्थः निष्पद्यते। एवं भूतः तत्र कश्चन अतीव शोभनः विचारः भगवता भाष्यकारेण अत्र प्रदत्तः वर्तते। तो एवं भूतः विचारः अत्र समागतः। अग्रे सूत्रं वर्तते ङिच्च ङिदनकालोप्यन्तस्यैव स्यात् इति सूत्रार्थः एतस्य वर्तते। भवन्तः सर्वे जानन्ति एव सूत्रार्थम्। अत्र कः विचारः? अत्र भगवान् भाष्यकारः तत्र विचारयति तातंग अन्त्यस्य स्थाने कस्मान्न भवति ङिच्चालान्त्यस्य इति प्राप्नोति। एतस्य सूत्रस्य यः अर्थः ङिदनकालोप्यन्तस्यैव स्यात्। यथा अनङ् वर्तते, अन्येपि ये आदेशाः एवं भूताः सन्ति ते सन्ति। तो सर्वे एवं भूताः आदेशाः आगमा वा आदेशाः तत्र ङिच्च इति सूत्र सहकारेण अन्त्यस्य अलः स्थाने भवन्ति। तो तुह्योस्तातङ्गा शिष्यनत्रस्याम् इति सूत्रे यः तातङ् वर्तते तस्य प्रवृत्तिः अन्त्ये कथं न भवति? सः सम्पूर्णस्य उद्देश्यस्य स्थाने कथं विधीयते इति प्रश्नः। एतत्समाधानं भाष्यकारः विदधाति तातङ्गितकरणस्य सावकाशत्वात् विप्रतिषेधत्वात् सर्वादेशः। तात्पर्यं किं वर्तते? ङिच्च इति सूत्रम् अनेकाल्शिस्रवस्य इत्यस्य अपवादसूत्रं वर्तते। तर्हि यदा अपवादत्वात् तं प्रवाद्य ये गीतसंज्ञकाः आदेशाः सन्ति तेषाम् अन्त्यस्य स्थाने विधानं करोति तु सर्वस्य स्थाने। किन्तु अत्र किं गीतकरणस्य प्रयोजनं यदा अन्यत्र सिद्ध्यति तर्हि तस्मिन् विषये तस्य अपवाद सामर्थ्यं यत् वर्तते तत् न्यूनं जायते। अतएव एका परिभाषा वर्तते अवादो यद्यन्यत्र चरितार्थः तर्हि उत्सर्गेण बाधते। तो एवं तातंग यद् गीतकरणस्य प्रयोजनं तत् अन्यत्र वर्तते। कुत्र वर्तते इति भाष्यकारः समददाति तातंग गीतकरणं सावकाशम्। तातंग यद् गीतकरणं वर्तते तस्य सामर्थ्यम् अत्र सर्वादेश विधानार्थं नास्ति। कथं? तस्य तत्र अवकाशः कुत्र? गुणवृद्धि प्रतिषेधार्थः ङकारः। गुणवृद्धि प्रतिषेधार्थः तस्य अवकाशः वर्तते। तातंग गीतकरणस्य सावकाशत्वात् विप्रतिषेधत्वात् सर्वादेशः भविष्यति। तातंग गीतकरणस्य सावकाशत्वात् विप्रतिषेधात् सर्वादेशः भविष्यति। अर्थात विप्रतिषेधात् तत्र सर्वादेशः स्यात्, तस्य स्थाने तत्र प्रवृत्ति न भवेत् इत्यर्थः। समाद्धेतोः अत्र एवं भूतः
अत्र विचारः आगतः यत् तातङ् विषये एतस्य सूत्रस्य प्रवृत्तिर्न भवति कथं तत्र ङिच् इति सूत्रं परत्वात् बाधित प्रबाद्य अनेकालस्य स्रवस्य सूत्रेण स्रवस्य स्थाने एव तातङ्गः प्रवृत्तिर्भवति इति। अत्र प्रयोजनानां तद्वक्तं यन्नियोगतः स्यात् यदि चायं नियोगतः सर्वादेशः स्यात् तत् एतत् प्रयोजनं स्यात् कुतो नु खल्वेतद् ङित्करणात् अयं सर्वादेशः भविष्यति न पुनः अन्तस्य स्यादिति। अत्र यत् समाधानं पूर्वं दत्तं गुणवृद्धिप्रतिषेधार्थः अङ्गकारः तो तातङ् ङित्करणस्य सावकत्वाद् विप्रतिषेधः सर्वादेशः भविष्यति। एतस्मिन् विषये भाष्यकारः चिन्तयति सः कथयति एतत् प्रयोजनं न भवितुमर्हति। कथं न प्रयोजनं भवितुमर्हति तो प्रयोजनं नाम तद् वक्तव्यं यन्नियोगतः स्यात् अर्थात् तत् प्रयोजनं तत्र सर्वत्र सर्वादेशत्वेन तस्य स्वरूपं चेत् निश्चितं स्यात् तर्हि तत् प्रयोजनं भवितुमर्हति। अत्र एतत् प्रयोजनं कथं भवितुमर्हति यतोहि अत्र एतस्य यदि चायं नियोगतः सर्वादेशः स्यात् तत् एतत् प्रयोजनं स्यात् अर्थात् सर्वत्र यदा तातङ् ङित्करण यत्र तातङ्गः तत्र सर्वत्र सर्वादेशत्वेन तस्य स्वरूपं स्यात् तर्हि अयं भवितुमर्हति। कुतो न खलु एतद् ङित्करणात् अयं सर्वादेशः भविष्यति न पुनः अन्त्यस्य स्यात्। ङित्करणात् अयं सर्वादेशः कथं भवति अन्त्यस्य स्थाने कथं न भवति। अत्र विचारयति भाष्यकारः एवं तर्हि एतदेव ज्ञापयति न तातङ् अन्त्यस्य स्थाने भवति। अत्र तातङ् यत् अन्त्यस्य स्थाने भवति अतएव ज्ञायते यदेतं ङितं करोति न तातङ् अन्त्यस्य स्थाने भवति यदेतं ङितं करोति। अत्र किम् एतस्य प्रयोजनं वर्तते तो इतरथा हि लोट एरुप् प्रकरणे एव ब्रूयात् अर्थात् एतस्मिन् विषये यतोहि अत्र कारणम् इत्थं वर्तते तुह्योस्तातङ्गाशिष्यनत्रस्याम् इति सूत्रं वर्तते तो अत्र ङितकरणं विनापि अत्र एरुः इत्यत्र प्रकरणे तातङ्गि विधीयमाने अन्त्यादेशत्वं सिद्धं पुनः अत्र ङित्करणं किमर्थं तो तदेव अत्र यतोहि अत्र तुह्योस्तातङ्गास्य तु और तु हि इत्यस्य स्थाने तातङ् भवति तो अत्र ङित्करणं विनापि अत्र स्यात् ङित्करणं किमर्थं ङित्करणमेव व्यर्थं स्यात् अतएव एतस्य सूत्रस्य अत्र सर्वादेशत्वं सिद्ध्यति अर्थात अत्र तत्सामर्थ्यात् सर्वादेशत्वं स्यात्। अत्र ङित्करणम् अत्र यतोहि अत्र तुह्योस्तातङ्गाशिष्यनादि सूत्रेण किं भवति तीत्यस्थाने हीत्यस्थाने तातङ् विधानं भवति। अत्र विधान सामर्थ्यात् तत् सर्वादेशत्वं स्वयमेव स्यात् ङित्करणमेव अनर्थकं स्यात् इति तात्पर्यम्। तेन अत्र एतत् सर्वं विचार्यैव अत्र तातङ्गे एतस्य ङिच् इति सूत्रस्य प्रवृत्तिर्न भवति फलतः सर्वादेशत्वम् एतस्य सिद्ध्यति। तो सर्वादेशत्व विधाने एतत् प्रयोजनम् एतत् सूत्र वर्तते अर्थात् तातङ् भिन्नस्थले सर्वेषु ङिदादेशेषु विषये ङिच् इति सूत्रं प्रवर्तते अथ च तत्र तातङ् विषये एतत् सूत्रं न प्रवर्तते यथा समाहितं। तो एवं रूपम् अत्र एवं भूतः विचारः अत्र संजातः। अग्रे आदेः परस्थिति सूत्रमस्ति तस्मिन् विषये विचारः अग्रे भविष्यति। अत्रैव अस्माभिः विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।